नमो नमो बान्धवाः सिद्धान्तकौमुद्याः भ्वादिप्रकरणपाठे अद्य पञ्चनवत्यधिकशततमे भवतां सर्वेषां स्वागतम् अस्ति। विगते पाठे गाङ्गतौ इति धातोः रूपाणि सर्वेषु लकारेषु साधयित्वा प्रदर्शितानि। ततः अग्रे अद्य कुं घुं उं ङुं शब्दे इत्येतेषाम् अग्रे अन्येषां च केषाञ्चित् धातूनां रूपाणि उच्यन्ते। एते सर्वे धातवः ङितः सन्ति, डीङ् पर्यन्ताः ङित्वात् आत्मनेपदिनः सन्ति इति उक्तमेव पूर्वम्। धातोः रूपाणि वक्तव्यानि, प्रक्रियायां कश्चन विशेषो नास्ति। कुङ् धातोः लटि प्रथम पुरुष एकवचने तादेशे शपि शपि परे धातोः उकारस्य गुणे ओकारे अवादेशे कवते कवेते कवन्ते कवसे कवेथे कवध्वे कवे कवावहे कवामहे। लिटि चुकुवे चुकुवाते चुकुविरे चुकुविषे चुकुवाथे चुकुविड्वे चुकुविध्वे चुकुवे चुकुविवहे चुकुविमहे। लोटि धातोः अनिट्त्वात् कोता कोतारौ कोतारा कोतासे कोतासाथे कोताध्वे कोताहे कोतास्वहे कोतास्महे। लृटि कोष्यते कोष्येते कोष्यन्ते कोष्यसे कोष्येथे कोष्यध्वे कोष्ये कोष्यावहे कोष्यामहे। लोटि कवतां कवेतां कवन्तां कवस्व कवेथां कवध्वं कवै कवावहै कवामहै। लङि अकवत अकवेताम् अकवन्त अकवथाः अकवेथाम् अकवध्वम् अकवे अकवावहि अकवामहि। विधिलिङि कवेत कवेयातां कवेरन् कवेथाः कवेयाथां कवेध्वं कवेय कवेवहि कवेमहि। आशीर्लिङि कोशिष्ट कोशीयास्तां कोशीरन् कोशिष्ठाः कोशीयास्थां कोशीध्वं कोशीय कोशीवहि कोशीमहि। लुङि अकोष्ठ अकोशाताम् अकोशात अकोष्ठाः अकोशाथाम् अकोढ्वम् अकोशी अकोशवहि अकोष्महि। लृङि अकोष्यत अकोष्येताम् अकोष्यन्त अकोष्यथाः अकोष्येथाम् अकोष्यध्वम् अकोष्ये अकोष्यावहि अकोष्यामहि। एवमेव घुङ् धातोः रूपाणि तथैव भविष्यन्ति। ककार्यस्थाने घकारः वर्तते। लटि घवते लिटि जुघुवे लोटि घोता लृटि घोष्यते लोटि घवतां लङि अघवता। विधिलिङि घवेत आशीर्लिङि घोषिष्ट लुङि अघोष्ट लृङि अघोष्यत। अग्रे अस्ति उङ् धातुः। उङ् धातोः उकारस्य गुणः ओकारः भवति। ओकारस्य अवादेशे रूपं भवति लटि अवते अवते अवेते अवन्ते अवसे अवेथे अवध्वे अवे अवावहे अवामहे। लिटि प्रथम पुरुष एकवचने तादेशे तस्य एषादेशे धातोः द्वित्वे उ ए। अत्र द्वयोः उकारयोः सवर्णदीर्घः अपि प्राप्तः, किञ्च एकारे परे अजादौ प्रत्यये उकारस्य अचिष्णु धातु भ्रुवां ययोरियङ्मुगौ इति उवङ्गादेशोऽपि प्राप्तः। तत्र वारणादाङ्गं बलीयः इति परिभाषया सवर्णदीर्घः
वारणकार्यं वर्तते, उभङ्गादेशश्च आङ्गकार्यं वर्तते। अतः वारणं सवर्णदीर्घं बाधित्वा आङ्गस्य बलीयत्वात् प्रथमम् उवङ्गादेशो भवति। उकारस्य उवङि कृते उ उब ए, ततः सवर्ण दीर्घे उब ए सम्मेलने उवे इति रूपं भवति। एवं च लिटि रूपाणि भवन्ति उवे उवाते उविरे, उविषे उवाथे उविढ्वे, उवे उविमहे उविमहे। लोटी धातु उकारस्य गुणे ओकारे, ओता ओतारौ ओतारा, ओतासे ओतासाथे ओताद्वे, ओताहे ओतास्वहे ओतास्महे। लिटि ओष्यते ओष्येते ओष्यन्ते, ओष्यसे ओष्येथे ओष्यद्वे, ओष्ये ओष्यावहे ओष्यामहे। लोटी अवताम अवेताम अवन्ताम, अवस्व अवेथाम अवध्वम, अवै अवावहै अवामहै। लङि आडागमे आटश्च इति वृद्धौ, आवत आवेताम आवन्त, आवथाः आवेथाम आवध्वम, आवै आवावहै आवामहै। विधिलिंगी अवेत अवेयाताम अवेरन, अवेथाः अवेयाथाम अवेध्वम, अवेय अवेबहि अवेमहि। आशीर्लिंगी ओशिष्ट ओशियास्ताम ओशिरन, ओशिष्ठाः ओशियास्थाम ओशिध्वम, ओशिय ओशिवहि ओशिमहि। लुङि औष्ट औषाताम औषत, औष्ठाः औषाथाम औढ्वम, औषि औष्वहि औष्महि। लृङि औष्यत औष्येताम औष्यन्त, औष्यथाः औष्येथाम औष्यध्वम, औष्ये औष्यावहि औष्यामहि। तथा अग्रे वर्तते ङुङ्। ङुङ् अस्य उकारस्य धातोः शपि परे गुणे अवादेशे ङवते, ङवते ङवेते ङवन्ते ङवसे ङवेथे ङवद्वे ङवे ङवावहे ङवामहे। नासिकायाः प्रयोगः अत्र प्राचुर्येण विधातव्यः। लिटि धातोर्द्वित्वे पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे कवर्गस्य ङकारस्य कुहोश्चुः इति चुत्वे ञकारादेशे वर्ग पंचमः युवे रूपाणि भवन्ति। लिटि युवे युवाते युवीरे युविषे युवाते युविढ्वे युविध्वे युवे युविवहे युविमहे। लुटि ङोता लिटि ङोष्यते, लोटि ङवताम, लङि अङवत, विधिलिंगि ङवेत, आशीर्लिंगि ङोशिष्ट, लुङि अङोष्ट, लृङि अङोष्यत। अन्ये तो उङ कुङ खुङ गुङ घुङ ङुङ इत्याहुः। अन्य आचार्याः एते धातवः शब्दे सन्ति इति वदन्ति। तत्र उङ पूर्वम् उक्त एव, कुङ अयमपि पूर्वम् उक्तः, खुङ गुङ एतौ द्वौ पूर्वम् अनुक्तौ स्तः। घुङ अपि उक्तः ङुङ अपि उक्तः। तर्हि खुङ गुङ एतयोः द्वयोः धातुओः रूपाणि सहैव वक्तव्यानि। खुङ धातोः खवते, गुङ धातोः गवते। लिटि चुखुवे जुगुवे, लुटि खोता गोता, लिटि खोष्यते घोष्यते, लोटि खवताम गवताम, लङि अखवत अगवत, विधिलिंगि खवेत गवेत, आशीर्लिंगि खोशिष्ट गोशिष्ट, लुङि अखोष्ट अगोष्ट, लृङि अखोष्यत अगोष्यत। सर्वेषां रूपाणि उक्तानि। ग्रंथे कानिचन रूपाणि लिखितानि। कवते घुङ धातोः लटि, चुकुवे लिटि, घवते घुङ धातोः लटि, अवते उङ धातोः लटि, उवे उवे उङ धातोः लिटि, वारणादांगम बलीयः इत्युवङ्, उ ए
इत्यस्यां दशायां सवर्णदीर्घं बाधित्वा पूर्वम् उभङ्गादेशो भवति बारणादाङ्गं बलीयः इति परिभाषया। उभङ्गादेशे कृते सति ततः सवर्णदीर्घो भवति, अतः उवे इत्यादीनि रूपाणि जायन्ते। अस्यैव उङ् धातोः लुटि ओता लृटि ओष्यते आशीर्लिङ्गि ओशिष्ट लुङि औष्ट इति रूपाणि लिखितानि सन्ति। गुङ् धातोः लटि ङवते लिटि ङुवे लुटि ङोता एतानि काञ्चन रूपाणि लिखितानि। अस्माभिः सर्वाणि रूपाणि निगदितानि। अग्रे च्युं ज्युं प्रुं प्लुं गतौ। गतौ अर्थे एते धातवः सन्ति। आपाततः चीनी भाषायाः शब्दाः इमे सन्ति इति प्रतीयते। च्युं धातोः रूपाणि लटि च्यवते। धातुः अस्ति च्यु, शपि परे उकारस्य गुणः अवादेशः, आत्मनेपदी वर्तते ङत्वात्। च्यवते च्यवेते च्यवन्ते च्यवसे च्यवेते च्यवद्वे च्यवे च्यवावहे च्यवामहे। च्यवन प्राशः। अत्र यः च्यवन शब्दः ऋषेर्नाम, तत्रापि अयमेव धातुः। च्यु धातोर् ल्युटि प्रत्यये धातोः उकारस्य गुणे अवादेशे ल्युटः यु इत्यस्य अनादेशे च्यवन शब्दः सिद्ध्यति। च्युतिः अस्यैव धातोः रूपं। च्यु धातोः क्तिनि प्रत्यये च्युतिः। च्युतं च्युतः क्तौ प्रत्यये। न च्युतः इति अच्युतः। भगवतः श्रीहरेर्नाम वर्तते अच्युतं केशवं रामनारायणं। अच्युत चरण तरंगिणी शिव सिर मालती माल, हरि न बनायो सुरसरी कीजो इंदव भाल। कीदृशी भक्ति भरिता रचना वर्तते। तर्हि च्यु धातोः लटि रूपाणि उक्तानि, लिटि रूपाणि वक्तव्यानि। च्यु धातोर् लिटि लिटः स्थाने प्रथम पुरुषैकवचने तादेशे तस्य एषादेशे धातोर्द्वित्वे पूर्वस्य अभ्यास संज्ञायां तत्र हलादिशेषे चकारः शिष्यते, यकारः अभ्यासे लुप्यते। तर्हि रूपं किं भवति? चु च्यु ए। प्रत्ययस्य कृत्वात् धातोर् गुणो न भवति, अपितु उकारस्य उभङ्गादेशो भवति। तर्हि किं रूपं जायते? चुच्युवे। अग्रे चुच्युवाते चुच्युवीरे चुच्युविषे चुच्युवाते चुच्युविड्वे चुच्युविद्वे चुच्युवे चुच्युविवहे चुच्युविमहे। लुटि च्योता लृटि चोष्यते लोटि च्यवतां लङि अच्यवत विधिलिङि च्यवेत आशीर्लिङि च्योशिष्ट लुङि अच्योष्ट लृङि अच्योष्यत। प्रमादात् कुर्वतां कर्म प्रत्यवेताध्वरेखुयत् स्मरणादेव तद्विष्णोः सम्पूर्णं स्यादिति श्रुतिः। अत्र प्रत्यवेत इति यद्रूपं तदस्य धातोः प्र इत्युपसर्गपूर्वकः च्यवेत इति प्रयोगः। कस्मिन् लकारे? च्यु धातोर् विधिलिङि प्रथम पुरुषैकवचने किं रूपं भवति? च्यवेत। तत्र प्र इत्युपसर्गयोगे प्रत्यवेत। यदि कथञ्चित् प्रत्युतेः आशंका स्यात् तदा विष्णुस्मरणेन सा आशंका निरस्ता भवति, कर्मणः संपूर्णता जायते। अग्रे अस्ति ज्युङ् धातुः। अस्यापि रूपाणि तथैव। लटि ज्यवते लिटि जुज्युवे
लुटी ज्योता लृटी ज्योष्यते लोटी ज्यवताम लंगी अज्यवत विधिलिंगी ज्यवेत आशीर्लिंगी ज्योशिष्ट लुंगी अज्योष्ट लिंगी अज्योष्यत। प्रुंग धातो लटी प्रवते लिटी पुप्रुवे लुटी प्रोता लिटी प्रोष्यते लोटी प्रवताम लंगी अप्रवता विधिलिंगी प्रवेत आशीर्लिंगी प्रोशिष्ट लुंगी अप्रोष्ट लिंगी अप्रोष्यत। तथैव पुलुंग धातो लटी प्लावते लिटी पुप्लुवे लुटी प्लोता लिटी प्लोष्यते लोटी प्लवताम लंगी अप्लवता विधिलिंगी प्लवेत आशीर्लिंगी प्लोशिष्ट लुंगी अप्लोष्ट लिंगी अप्लोष्यत। अस्यैव प्लुंग धातोः रूपं वर्तते प्लुतः ऊकालो झ्रस्व दीर्घ प्लुतः। प्लु धातु त प्रत्यये प्लुत शब्द सिद्धि प्लुति ही मंडूक प्लुति ही उच्यते मंडूक प्लुत्यानुवृत्ति भवति मध्येषु सूत्रेषु अनुवृत्तिर्न भवति ततः अग्रिमेषु सूत्रेषु भवति कस्यचित् पदस्य अनुवृत्तिः तदा उच्यते मंडूक प्लुत्या अनुवर्तते। कालिदास प्रयोगे पश्योदग्रप्लुतत्वाद् वियति बहुतरं स्तोकमुर्व्यां प्रयाति। उदग्रप्लुतत्वात् अस्यैव धातोः क्तान्तस्य प्रयोगः। अग्रे किमस्ति कुलुङ् कुलुङ् इत्येके केचन वदन्ति गतौ अर्थे क्लुङ् अयमपि धातुः अस्ति। अस्य धातोः रूपाणि लटि क्लवते लिटि चुक्लुवे लुटि क्लोता लिटि क्लोष्यते लोटि क्लवताम लंगी अक्लवत विधिलिंगी क्लवेत आशीर्लिंगी क्लोशिष्ट लुंगी अक्लोष्ट लिंगी अक्लोष्यत। रुंग गतिरेषणयोः गतौ अर्थे रेषणे च अर्थे अयम रुंग धातुः वर्तते। रेषणं किं भवति उच्यते रेषणं हिंसा। पूर्वम् आगतोऽयं धातुः रुष ऋष हिंसार्थाः। हिंसायाम् अर्थे रुष धातुः अपि वर्तते ऋष धातुः अपि वर्तते। ऋष धातोः जुडन्तं रूपं रेषणं रेषणं हिंसनं तत्रैव अर्थे रुंग धातुः अस्ति। अयं धातुः सेट वर्तते। ऊ दृढीदन्तैर् यौति रू अत्र पाठः वर्तते। अजन्तेषु शेटां धातूनां पाठो वर्तते येषां पाठो न वर्तते ते अनिटः भवन्ति। हलन्तेषु धातुषु अनिटां पाठो वर्तते येषां पाठो न वर्तते ते सेटाः भवन्ति। अजादिषु अयमस्ति रु धातुः सः कारिकायां पठितः ततः पठितेभ्यः अन्ये धातवः भवन्ति अनिटः अयं तु सेट् अस्ति। रूपाणि लटि रवते रवेते रवन्ते रवसे रवेथे रवध्वे रवे रवावहे रवामहे। लिटि रुरुवे रुरुबाते रुरुवीरे रुरुविषे रुरुबाथे रुरुविड्वे रुरुविध्वे रुरुवे रुरुविवहे रुरुविमहे। अत्र आर्धातुकस्य बलादेः इत्यनेनैव इडागमः न तु क्रादिनियमेन अनिस्सु क्रादिनियमः प्रवर्तते। लुटि रविता रवितारौ रवितारः रवितासे रवितासाथे रविताध्वे रविताहे रवितास्महे रवितास्महे सेट् धातुः वर्तते। धातुः सेट् अस्ति इडागमो भविष्यति धातोः उकारस्य गुणः अवादेशो भविष्यति अतः रविता इत्यादीनि रूपाणि जायन्ते। लिटि
रविष्यते रविष्यते रविष्यन्ते रविष्यसे रविष्यते रविष्यद्वे रविष्ये रविष्यावहे रविष्यामहे। लोटी रवताम रवेताम रवंताम रवस्व रवेताम रवध्वम रवै रवावहै रवामहै। लंगी अरवता अरवेताम अरवंता अरवथा अरवेताम अरवध्वम अरवे अरवावहि अरवामहि। विधिलिंगी रवेत रवेयाताम रवेरन रवेथा रवेयाताम रवेध्वम रवेय रवे वही रवे मही। आशीर्लिंगी रविशिष्ट रविशियास्ताम रविशीरन रविशिष्ठा रविशियास्ताम रविशीध्वम रविशीध्वम रविशीय रविशी वही रविशी मही। लुंगी अरविष्ट अरविशाताम अरविशत अरविष्ठा अरविशाताम अरविध्वम अरविशी अरविश वही अरविष्मही। लिंगी अरविष्यत अरविष्यताम अरविष्यन्त अरविष्यथा अरविष्यताम अरविष्यध्वम अरविष्ये अरविष्यावहि अरविष्यामहि। एवं प्रकारेण रुङ् धातोः रूपाणि सर्वाणि निगदितानि। अग्रे धातुः वर्तते धृङ् अवध्वंसने। ध्वंसने अर्थे धृङ् धातुः अस्ति आत्मनेपदी। लटि ध्रि धातोः रूपाणि धारते धरेते धरन्ते धरसे धरेथे धरध्वे धरे धरावहे धरामहे। शापि परे ऋकारस्य गुणः ऋकारस्य स्थाने जायमानः गुणः रपरः भवति अर इत्यादेशो भवति। लिटि दध्रे ध्रि धातोः लिटि लिटः स्थाने आत्मनेपदे प्रथम पुरुषैक वचने तादेशे तस्य एषादेशे ध्रि इत्यस्य द्वित्वे ध्रि ध्रि ए पूर्वस्य अभ्यास संज्ञायाम् अभ्यासे उरत इति ऋकारस्य अत्वे रपरत्वे धर ध्रि ए अभ्यासे हलादिशेषे ध ध्रि ए दकारस्य जस्त्वे अभ्यासे चर्च इत्यनेन दकारे द ध्रि ए प्रत्ययस्य कित्वात् धातोः गुणो न भवति प्राप्तस्य गुणस्य किंच इति निषेधो भवति ततः ऋकारस्य यण् भवति। यणीकृते रूपाणि भवन्ति दध्रे दध्राते दध्रिरे दध्रिषे दध्राते दध्रिढ्वे दध्रे दध्रिवहे दध्रिमहे। लुटि धर्ता धर्तारौ धर्तारः धर्तासे धर्तासाथे धर्ताद्वे धर्ताहे धर्तास्वहे धर्तास्महे। लृटि ऋकारात् ऋकारान्तत्वात् स्यस्य इदागमो भवति ऋटिधनोऽस्ये धरिष्यते धरिष्येते धरिष्यन्ते धरिष्यसे धरिष्येथे धरिष्यद्वे धरिष्ये धरिष्यावहे धरिष्यामहे। लोटि धरताम धरेताम धरन्ताम धरस्व धरेताम धरध्वम धरै धरावहै धरामहे। लंगी अधरत अधरेताम अधरन्त अधरथा अधरेताम अधरध्वम अधरे अधरावहि अधरामहि। विधिलिंगी धरेत धरेयाताम धरेरन धरेथा धरेयाताम धरेध्वम धरेय धरेवहि धरेमहि। आशीर्लिंगी स्युडागम विशिष्टस्य प्रत्ययस्य कित्वं भवति। केन सूत्रेण भवति कित्वम्? उश्च विवर्णात् परौ झलादि लिंग आत्मनेपद परः सिच्च स्युडागम विशिष्टः लिंग जलादि अस्ति। इडागमस्तु अत्र नास्ति अन्यत् धातुः अस्ति। अतः तस्य कित्वं भवति। कित्वात् धातोः ऋकारस्य प्राप्तस्य गुणस्य किंच इति निषेधो भवति। तेन रूपाणि भवन्ति धृशिष्ट धृषीयास्तां धृषीरन् धृषीष्ठा धृषीयास्तां धृषीढ्वं धृषीय धृषीवहि धृषीमहि। लुङि तत्रापि सिच् वर्तते जलादिः तस्यापि कित् संज्ञा भवति। कित्वात् गुणनिषेधो भवति। किंच झलि परे ह्रस्वादङ्गात् इति सूत्रेण सिचः लोपो भवति। यत्र झल् परः तत्र लोपः यत्र झल् परो नास्ति तत्र लोपो न भवति। त प्रत्यये परे लोपो भवति थास् प्रत्यये परे लोपो भवति ध्वमि प्रत्यये लोपो भवति। तर्हि रूपाणि भवन्ति अधृत अधृषाताम् अधृषत अधृथाः अधृषाथाम् अधृढ्वम् अधृषि अधृष्वहि अधृष्महि।
लृङि अधरिष्यत अधरिष्येताम अधरिष्यन्त अधरिष्यथा अधरिष्येथाम अधरिष्यध्वम अधरिष्ये अधरिष्यावहि अधरिष्यामहि। अत्र भवतु पाठविरामः। ओम शांति शांति शांति।